अस्मत् श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। चूडामणिकृतविधुः वलयीकृतवासुदेः भवोद्भूतभव्याय लीलाकाण्डः पण्डितः। इदानीम् अस्माकं चिन्तनविषयः हस्तपाठविषये यदा प्रत्यक्षविषये उक्तं तदेव किञ्चित् चिन्तनीयम् अस्ति। घ्राणजादिप्रभेदेन प्रत्यक्षं षड्विधं मतम् इति कारिका। घ्राणज इत्युक्ते घ्राणेन जायते तत् जन्यप्रत्यक्षं। घ्राणज प्रत्यक्षम् इत्युक्ते अत्र जन्यप्रत्यक्षमेव वर्तते। घ्राणजादिप्रभेदेन इत्युक्ते भेदात्, घ्राणजादिभेदात् प्रत्यक्षं कतिविधं भवति? षड्विधं भवति इति कृतं। जन्यप्रत्यक्षं विभजते घ्राणजादेति। घ्राणजादेति किं भवति षड्विधम् इति इदानीं ग्रन्थकारः वदति। घ्राणजं घ्राणेन जायते, घ्राणेन यज्जन्यप्रत्यक्षं भवति तत् घ्राणजं, रसनया यज्जन्यप्रत्यक्षं रसनं, चक्षुषा यज्जन्यप्रत्यक्षं चाक्षुषं, स्पर्शेन त्वचा यज्जन्यप्रत्यक्षं स्पर्शनं, श्रोत्रा यज्जन्यप्रत्यक्षं श्रोत्रं, मनसा यज्जन्यप्रत्यक्षं मानसम् इति षड्विधं प्रत्यक्षम्। इन्द्रियाणि अस्माकं बहिरिन्द्रियाणि पञ्च, अन्तरिन्द्रियमिति मनः, षडिन्द्रियाणि अस्माकं स्वीक्रियते खलु न्यायशास्त्रे। तदेव षडिन्द्रियैः षट्प्रत्यक्षमपि तत्र भवति इति एवम् उक्तमस्ति। न च ईश्वरप्रत्यक्षस्य अविभजनात् न्यूनत्वम्। ईश्वरविषये विभागः एव न कृतः। ईश्वरप्रत्यक्षस्य न्यूनत्वं नास्ति वा प्रत्यक्षविषये इत्युक्ते जन्यप्रत्यक्षस्यैव निरूपणीयत्वात्। परन्तु वयं जन्यप्रत्यक्षस्यैव निरूपणं कुर्मः, ईश्वरप्रत्यक्षस्य न कुर्मः। उक्तसूत्र अनुसारात् पूर्वमेव गौतममहर्षिणा यत् सूत्रे उक्तं तत्र अनुसारात् इदानीं जन्यप्रत्यक्षस्यैव अस्माभिः निरूपणं क्रियते इति वदति। घ्राणस्य गोचरो गन्धः गन्धत्वादिरपि स्मृतः, तथा रसो रसज्ञः, तथा शब्दोऽपि च श्रुतेः शब्दः च। श्रोत्रा शब्दं ग्रह्यते खलु, तदा रसनायाः रसज्ञाया नास्ति इति, रसनायाः शब्दोऽपि रसनायाः तदा रसनायाः रसः गृह्यते खलु, तदेव उक्तं। घ्राणस्य गोचरः, गोचरः इत्युक्ते ग्राह्यः। घ्राणेन्द्रियेण गन्धः ग्राह्यः भवति। यदा घ्राणेन्द्रियेण गन्धः ग्राह्यः तदा घ्राणेन्द्रियेण गन्धत्वमपि ग्राह्यते, गन्धभावः अपि गृह्यते। एतन्नेव अस्ति सर्वेषां विदितमेव। येन इन्द्रियेण या व्यक्तिः गृह्यते तेनैव इन्द्रियेण तद्गता जातिः तदभावस्य गृह्यते इति अस्माकं पठितमेव आसीत्। तदैव अतः घ्राणेन गन्धः गन्धत्वं गन्धाभावः स्वीक्रियते, तदैव रसनया रसः रसत्वं रसाभावः स्वीक्रियते। श्रुतेः इत्युक्ते श्रोत्रेण शब्दः शब्दत्वं शब्दाभावश्च स्वीक्रियते इति उक्तम् आसीत्। तदनन्तरं गोचरः इति ग्राह्यः इति वदति। गोचरः इत्युक्ते ग्राह्यः इत्यर्थः। गन्धत्वादिरिति वदति। गन्धत्वादिः आदिपदात् सुरभित्वा आदिपरिग्रहः। गन्धत्वादि आदिपदं किमर्थम् इत्युक्ते गन्धत्वे सुरभित्वं वर्तते इति कारणात् आदिः इत्युक्तं। पुनः सुरभित्वादिपरिग्रहः किमर्थम् इत्युक्ते सुरभित्वम् असुरभित्वं च वर्तते, अतः सुरभित्वादिपरिग्रहः इत्युक्तं। गन्धस्य प्रत्यक्षत्वात् तद्वृत्तिजातिरपि प्रत्यक्षात् अस्माकं विदितमेव खलु। यदा गन्धस्य प्रत्यक्षत्वं भवति तदेव खलु गन्धस्य जातिरपि प्रत्यक्षं भवति, गन्धाभावः अपि प्रत्यक्षं भवति तेन इन्द्रियेण, तत् प्रत्यक्षं भवत्येव। किन्तु गन्ध आश्रयग्रहणे तु घ्राणस्य असामर्थ्यम् इति बोध्यं। किन्तु गन्ध आश्रयग्रहणं, गन्धाश्रयः कः भवति? पृथिवी भवति खलु, भूमिः पृथिवी एव भवति, तस्य ग्रहणं भवति वा इत्युक्ते घ्राणस्य असामर्थ्यं। यतः षडिन्द्रियेषु घ्राण रसना श्रोत्राः वर्तन्ते खलु, ते द्रव्यग्राहकाणि न इति अस्माभिः पठितमेव। द्रव्यग्राहकाणि चक्षुरेन्द्रियं वर्तते, त्वगिन्द्रियं वर्तते, मनेन्द्रियं वर्तते। एतत्रैव द्रव्यं ग्राह्यते, द्रव्याणि गृह्यन्ते। अतः अत्र घ्राणेन द्रव्यग्राहकत्वं नास्ति इति कारणात्
गन्ध आश्रयग्रहणे पृथिवी गृह्यन्ते, अतः घ्राणस्य असामर्थ्यमिति अस्माकं बोध्यं भवति। तथा रसः इति, तदैव रसः रसेन रसत्वादिसहितः, रसेन रसभावः रसत्वमपि गृह्यते। तदैव रसस्य यदि रसनेन्द्रियेण जलं अपः गृह्यते वा इत्युक्ते तदाश्रयस्य ग्रहणं न भवति। तदा शब्दोऽपि शब्दत्वादिसहितः, शब्दः अपि ग्राह्य, यदा शब्दः अपि श्रोत्रेण ग्राह्यते, शब्दत्वमपि ग्राह्यते, शब्दभावः अपि ग्राह्यते। तदर्थम् अत्र किञ्चित् वदति, गन्धः रसश्च उद्भूतः प्रत्ययः। यदा अस्माभिः गन्धः रसः स्वीकृतः प्रत्यक्षान्ते, यदा चक्षुषा घ्राणेन प्रत्यक्षं गन्धः, रसः इत्युक्ते रसनया प्रत्यक्षं यद्भवति तत् द्वयमपि यदा उद्भूतरूपः भवति तदैव प्रत्यक्षः भवेत्। उद्भूतत्वं नास्ति चेत् प्रत्यक्षः न भवेत् इति स्पष्टं करोति ग्रन्थकारः। उद्भूतरूपं नयनस्य गोचरी, द्रव्याणि तद्वन्ति पृथक्त्वसंख्या, विभागसंयोग परापरत्व स्नेहद्रवत्वं परिमाणयुक्तम्। नयनस्य उद्भूतरूपं गोचरी, नयनस्य चक्षुरिन्द्रियेण उद्भूतरूपमेव ग्राह्यं भवति। द्रव्याणि तद्वन्ति, तद्वन्ति द्रव्याणि इत्युक्ते उद्भूतरूपवन्ति द्रव्याणि किं भवन्ति? पृथिवी भवति, आपः भवति, तेजः, एतत्त्रयमेव खलु रूपवन्ति। अतः तद्वन्ति उद्भूतरूपवन्ति, रूपवन्ति द्रव्याणि ते एव भवन्ति, तेनैव गृह्यते, आश्रयः भवत्येव। पृथक्त्वसंख्या, पृथक्त्वं संख्या, विभागः, संयोगः, परत्वम् अपरत्वं, स्नेहः, द्रवत्वं, परिमाणयुक्तं, परिमाणयुक्तं तु परिमाणेन सह युक्तम्, एते सर्वे अपि यदा तावदेव न क्रियाजाते योग्यवृत्तिः समवायश्च तादृशः। क्रिया अपि, क्रिया इति उत्क्षेपण प्रसारण आकुञ्चन गमनानि इति वर्तते खलु कर्म, तदपि गृह्यते। येन गृह्यते वदन्ति, तद्गतया जातिः अपि गृह्यते। यदि योग्यवृत्तिः स्यात्, योग्यवृत्तिः अत्यावश्यकं। योग्यवृत्तिः इत्युक्ते प्रत्यक्षे योग्यः, यत् प्रत्यक्षे योग्यः भवति उद्भूतरूपत्वं तत्र अवश्यं वक्तव्यं भवति। अतः तादृशः समवायश्च, तादृशः तदेव समवायः च तत्र चक्षुः गृह्णाति, चक्षुः गृह्णाति। कथं गृह्णाति एतेषां सर्वेषां, कथं प्रत्यक्षं भवति इत्युक्ते सम्बन्धात् आलोक उद्भूतरूपयोः, आलोक प्लस् उद्भूत, आलोक उद्भूत रूपयोः मेलनेनैव, तेषां सम्बन्धेन, तयोः सम्बन्धेनैव चक्षुः सर्वाणि ग्रहीतुं शक्यते, ग्राहयितुं शक्यते। तथा एव अन्यदा यदि आलोकः नास्ति, प्रकाशः एव नास्ति, अन्धकारे चक्षुषा न गृह्यते। किं न गृह्यते इत्युक्ते उद्भूतरूपं, रूपं तु चक्षुषा एव गृह्यते खलु, रूपं रूपत्वं सर्वमपि चक्षुषा एव गृह्यते खलु, रूपाभावः सर्वमपि चक्षुषा गृह्यते। अतः आवश्यकं चक्षुरिन्द्रियेण यदि सर्वस्य ग्रहणं भवेत् इति चेत् तत्र सम्बन्धः वक्तव्यः। केन सम्बन्धात् गृह्यते इति चेत् आलोक उद्भूतरूपयोः सम्बन्धेनैव चक्षुः एतानि सर्वाणि ग्रहीतुं समर्थः भवति, प्रत्यक्षं कर्तुं समर्थः भवति। प्रत्यक्षयोग्यानि, तदपि प्रत्यक्षयोग्यानि भवेयुः। यत्र प्रत्यक्षयोग्यमेव नास्ति, रूपमेव नास्ति, तत्र वक्तुं न शक्यते। उद्भूतरूपम् इति, उद्भूतरूपम् इत्युक्ते किम् इत्युक्ते उद्भूतरूपं यदि प्रत्यक्षयोग्यः उद्भूतरूपं महत्त्वरूपं महत्त्वपरिमाणं तत्र वर्तते इति चेत् ग्रीष्म ऊष्मादौ अनुद्भूतरूपम् इति न तत् प्रत्यक्षं। तदा ग्रीष्मादौ ग्रीष्म ऊष्मा वर्तते खलु, एतद् अस्माभिः प्रथममेव पठितम् आसीत्, अस्माकम् आत्मनिरूपणे पठितमेव आसीत्। ऊष्मणः यदा प्रकृतिः, यदा पुरुषः इति साङ्ख्यमतखण्डनम् आसीत्, तत्र एतदेव उदाहरणं दत्तम् आसीत्। ग्रीष्म ऊष्माद्, ग्रीष्मकाले यत् घर्म वर्तते खलु, तत् ऊष्मं, तत्तु प्रत्यक्षं न भवति, रूपं नास्ति, तत्र रूपं नास्ति इति कारणात्
तत्र अनुद्भूतम् इत्युक्ते उद्भूतं प्रत्यक्ष योग्यं रूपं नास्ति तत्र, अतः न तत् प्रत्यक्षं भवति। तद्वन्ति इत्युक्ते उद्भूतरूपवन्ति। योग्या इति उक्तं खलु, योग्या इत्युक्ते पृथक्त्वादिकमपि योग्यव्यक्तिवृत्तितया बोध्यं। परिमाणयुक्तं पृथक्त्वं, संख्या, परत्वम्, अपरत्वं, द्रवत्वं, स्नेहः, ये सर्वमपि उक्तं खलु तत्र। तत्रापि योग्यव्यक्तिवृत्तितया तत्र व्यक्तेः योग्यता वर्तते, प्रत्यक्षयोग्यता वर्तते चेत्, योग्यवृत्तिः तत्र वर्तते चेत्, प्रत्यक्षार्थं यद् आवश्यकं तद् योग्यवृत्तिः तेषु वर्तते चेदेव तत्र ग्रहीतुं शक्यते, प्रत्यक्षं भवितुं शक्यते इति। तादृशः इत्युक्ते योग्यव्यक्तिवृत्तिः इत्यर्थः। तादृशः योग्यव्यक्तिवृत्तिः वर्तते, तादृशसमवायः, तादृशः समवायः इति उक्तं खलु तत्। तदा चक्षुर्योग्यत्वमेव कथं तदाह गृह्णाति इति। चक्षुर्योग्यत्वमेव कथं, चक्षुः एव योग्यत्वमिति कथं वदन्ति इत्युक्ते, गृह्णाति, चक्षुः गृह्णाति इति कथं वदन्ति इत्युक्ते, आलोकसंयोगः प्लस् उद्भूतरूपं च चाक्षुषप्रत्यक्षे कारणं भवति। तत्र द्रव्यचाक्षुषं प्रति तयोः समवायसम्बन्धेन कारणत्वं, द्रव्यचाक्षुषं प्रति तेषां समवायसम्बन्धेन कारणत्वं वर्तते। तयोः इत्युक्ते आलोकसंयोगस्य अथ च उद्भूतरूपस्य समवायसम्बन्धेन कारणत्वं वर्तते। द्रव्यसमवेतरूपादिप्रत्यक्षे स्वाश्रयसमवायसम्बन्धेन वर्तते। द्रव्यसमवेतरूपादिप्रत्यक्षे यतः द्रव्यसमवेतरूपं, द्रव्यचाक्षुषम् इत्युक्ते घटः अस्ति, आश्रयः घटः अस्ति, तत्र उपरि वर्तते आलोकः, आलोकसंयोगः प्लस् उद्भूतरूपं तत्र वर्तते, समवायेन आश्रये घटे वर्तते, अतः द्रव्यचाक्षुषं प्रति समवायसम्बन्धेन कारणत्वं। द्रव्यसमवेतरूपादिप्रत्यक्षः स्वाश्रयसमवायसम्बन्धेन, यद्घटे समवायसम्बन्धेन आलोकसंयोगः उद्भूतरूपं च वर्तते, तत्र यदा वर्तते तदा तेषु यदा घटे रूपादिप्रत्यक्षं भवेत् तदा तत्र किं भवति, स्वाश्रयसमवायसम्बन्धेन यदा वर्तते तदा द्रव्यसमवेतस्य रूपत्वात्, रूपं स्वाश्रयसमवायसम्बन्धेन, समवायसम्बन्धेन आलोकसंयोगः उद्भूतरूपं वर्तते, स्वाश्रयसमवायसम्बन्धेन घटस्य रूपादिप्रत्यक्षं भवति। घटे रूपे रूपत्वं यद् वर्तते तत् द्रव्यसमवेत, घटे समवेतं सत् समवायः सम्बन्धं यत् वर्तते तत् रूपत्वादेः द्रव्यसमवेतस्य रूपत्वादेः प्रत्यक्षे कारणं भवति, तदा स्वाश्रयसमवेतसमवायसम्बन्धः तत्र वर्तते। उद्भूतस्पर्शवत् द्रव्यं गोचरः सोऽपि च त्वचः। उद्भूतस्पर्शवत् द्रव्यम्, उद्भूतरूपवत् द्रव्यम् इदर्थं चाक्षुषप्रत्यक्षे उक्तम् आसीत्, इदानीं प्रारभति स्पर्शवत् द्रव्यम् इति। यद् उद्भूतस्पर्शवत्वं गृह्णाति तत् इन्द्रियं किं भवति, त्वक् भवति, त्वचः, सः गृह्णाति त्वचः, सोऽपि सच्च त्वचः इत्युक्ते त्वचः उद्भूतस्पर्शवत् द्रव्यं गृह्यते, ग्राह्यते, स्पर्श त्वचा ग्राह्यते, त्वचप्रत्यक्षं भवति। कस्य इत्युक्ते उद्भूतस्पर्शवत्तस्य वत् द्रव्यं यद् वर्तते तत्, यतः त्वचा तु द्रव्यप्रत्यक्षं भवत्येव खलु, त्वचा मनसा अथ च चक्षुषा द्रव्यप्रत्यक्षं भवति इति उक्तमेव आसीत् खलु। अतः रूपान्यत् चक्षुषः योग्यं, रूपम् अत्रापि कारणं, रूप अन्यत् चक्षुषः, रूप अन्यत् चक्षुषः योग्यं, रूपं यद् वर्तते रूपस्य अन्यत् यत् रूपं नास्ति, रूपं विहाय रूपभिन्नं, रूप अन्यत् इत्युक्ते रूपं नास्ति, रूप अन्यम् इत्युक्ते रूपभिन्नं, रूपं विहाय यत् सर्वमपि यद् वर्तते चक्षुषा यद् योग्यं भवति, द्रव्याध्यक्षे द्रव्याश्रयः तत्र स्यात्, द्रव्याश्रयत्वे एव अध्यक्षे इत्युक्ते आश्रयत्वे, द्रव्याध्यक्षे त्वचा तदेव मनसा ज्ञानकारणं, त्वचा
कारणं भवति मनसा तु ज्ञानस्य कारणं भवति मनः ज्ञानस्य कारणं भवति इति उक्तम् द्रव्याद्वक्ष्य त्वचः कारणं यदा रूपान्यत् चक्षुषः योग्यं सर्वमपि रूपम् अत्रापि कारणम् अत्रापि इत्युक्ते त्वचा अपि उद्भूतेति उद्भूतस्पर्शवद्द्रव्यं त्वचः गोचरः उद्भूतस्पर्शवत् यत् द्रव्यं भवति तत् त्वचा ग्राह्यं भवति सोऽपि उद्भूतस्पर्शः अपि स्पर्शत्वादिसहितः यदा उद्भूतरूपे उक्तं रूपं रूपत्वं रूपाभावः गृह्यते इति तदेव स्पर्शेऽपि स्पर्शः स्पर्शत्वं स्पर्शाभावः रूपान्यदिति रूपभिन्नं रूपत्वादिभिन्नं च यत् चक्षुषः योग्यं तत् त्वगिन्द्रियस्यापि ग्राह्यं रूपं विहाय रूपभिन्नं रूपत्वादिभिन्नं रूपाभावभिन्नं एतद् विहाय स अन्यद् यद्यपि उक्तं परिमाणं वा संयोगः वा विभागः वा द्रवत्वं वा रुरुत्वं वा स्नेहः वा एतत् सर्वमपि त्वचापि ग्राह्यमेव भवति रूपं केवलं रूपमेव त्वचा न गृह्यते चक्षुषा विना त्वचा न गृह्यते यदि रूपं न गृह्यते रूपत्वमपि न गृह्यते रूपाभावः अपि न गृह्यते यतः तेन इन्द्रियेण रूपमेव न गृह्यते चेत् या व्यक्तिः न गृह्यते तस्य अभावः तद्गता जातिरपि न गृह्यते खलु अतः त्वचा तत् रूपमपि न गृह्यते रूपत्वमपि न गृह्यते रूपाभावः अपि न गृह्यते अन्यत् सर्वमपि रूपं विहाय सर्वमपि त्वचा अपि गृह्यते यदा उक्तं तत्र यद्युक्तं प्रत्यक्षयोग्यम् उक्तं तदेव तत्र रसत्वं न उक्तं तदा ये किम् उक्तं तत्र तदेव अत्रापि कारिकायां उक्तं तदेव स्वीकरणीयं यत् ये चक्षुषा ग्राह्या गुणाः उक्ताः एवं गुणाः एव न इति नास्ति क्रियाजातयः क्रियाजातिः अपि उक्तं खलु योग्यवृत्तयः जातयः योग्यवृत्तयः क्रियाः इत्यपि उक्तं खलु ये योग्यवृत्तयः तदपि कर्मणि अपि तदा जातिषु अपि ते त्वचा ग्राह्याः एव भवन्ति संयोगः त्वचा गृहीतुं शक्यते विभागः त्वचा गृहीतुं शक्यते परिमाणं त्वचा गृहीतुं शक्यते स्पर्श तदा द्रवत्वं वर्तते वा न वा इति गृहीतुं शक्यते त्वचा सर्वमपि रूपं विहाय उक्तं सर्वमपि यदि कारिकायाम् उक्तं खलु तत्सर्वमपि संख्या तद् उक्तं खलु तद् सर्वमपि त्वचा गृहीतुं शक्यते एव अत्रापि त्वगिन्द्रियजन्येऽपि द्रव्यप्रत्यक्षे रूपं कारणं त्वगिन्द्रियजन्येऽपि द्रव्यप्रत्यक्षे रूपं कारणं द्रव्यं यदि प्रत्यक्षं भवेत् चेत् तत्र रूपं कारणं भवेत् तदा च बहिरिन्द्रियजन्यद्रव्यप्रत्यक्षे रूपं कारणं बहिरिन्द्रियेण यज्जन्यद्रव्यप्रत्यक्षं भवेत् द्रव्यस्य प्रत्यक्षं भवेत् तत्र रूपं कारणं यदि बहिरिन्द्रियेण जन्यं द्रव्यं वर्तते खलु द्रव्यं तु सर्वं वर्तते पृथिवी तेजो वायुः आकाशं यत् आकाशं तु वयं प्रत्यक्षेण न पश्यामः यत् प्रत्यक्षयोग्यम् इत्यपि उक्तं खलु अतः पृथिवी अपु तेजः एव खलु द्रव्याणि प्रत्यक्षाणि भवन्ति अतः त्वगिन्द्रियजन्येऽपि द्रव्यप्रत्यक्षे रूपं कारणं यद्यपि क्वचित् त्वगिन्द्रियेण गृह्यते चेदपि रूपप्रत्यक्षे तु अवश्यं चक्षुषः कारणत्वं वर्तते तथा च बहिरिन्द्रियजन्यद्रव्यप्रत्यक्षे रूपं कारणं रूपं नवीनास्तु बहिरिन्द्रियजन्यद्रव्यप्रत्यक्षे न रूपं न वा स्पर्शः कारणम् इति प्रमाणाभावात् तत् प्रमाणं नास्ति इति कारणात् रूपं वा स्पर्शः वा न कारणं बहिरिन्द्रियजन्यद्रव्यप्रत्यक्षे यतः यत् चक्षुषा द्रव्यं गृह्यते प्रत्यक्षं भवति तत् त्वचा न भवति यत् त्वचा स्पर्शः गृह्यते तत् चक्षुषा गृहीतुं न शक्यते अतः तत्र रूपं वा स्पर्शः वा न कारणं प्रमाणाभावात् किन्तु चाक्षुषप्रत्यक्षे रूपं स्पर्शनप्रत्यक्षे स्पर्शः कारणम् इति अन्वयव्यतिरेकम् अस्माभिः पठितमासीत् तत्सत्ये तत्सत्त्वं तदभावे तदभावः तत्सत्ये तत्सत्त्वम् अन्वयं भवति तदभावे तदभावः व्यतिरेकं भवति यदा रूपसत्त्वे
रूपप्रत्यक्षं भवति। रूपाभावे रूपस्य प्रत्यक्षं न भवति। तदैव स्पर्शप्रत्यक्षे स्पर्शः कारणं भवति, स्पर्शाभावे स्पर्शनप्रत्यक्षं न भवति। एवमेव गृहीतव्यं भवति। तदैव बहिरिन्द्रियजन्यद्रव्यप्रत्यक्षमात्रे किं कारणं? बहिरिन्द्रियजन्यद्रव्यप्रत्यक्षमात्रे बहिरिन्द्रियैः यदा जन्यप्रत्यक्षं भवति तद् द्रव्यस्य प्रत्यक्षं भवति। तत्र कारणं किमित्युक्ते न किञ्चित् इति वदन्ति। तत्र कारणं किमपि नास्ति। यतः यदा किञ्चित् कारणं वदामः चेत् तत्र कल्पनाप्रपञ्चः सृजनीयः भवति। यतः आत्मा वर्तते, आत्मनि ये वर्तन्ते तेषां प्रत्यक्षः न भवति खलु। अतः आत्मावृत्ति इति तत्र वक्तव्यं भवति। यदा आकाशस्य तत्र वर्तमानः शब्दः तत्र न प्रत्यक्षं भवति इति कारणात् शब्दभिन्नः इति तत्र वक्तव्यं भवति। तदैव क्रियाया यदा वदामः तत्र विशेषगुणवत्वं, तदा कालदिशां यदि वर्तते, कालदिशां तत्र प्रत्यक्षयोग्यत्वे कारणं नास्ति वा इत्युक्ते तत्र किञ्चित् अन्यत् तत्र योजनीयं भवति। विशेषगुणवत्वम् इत्यपि इति वा प्रयोजकम् अस्ति। एतत् सर्वमपि आत्मावृत्ति इति ध्येयं भवति, सद्भिन्नम् इति ध्येयं भवति, विशेषगुणवत्वम् इति ध्येयं भवति। एतत् सर्वमपि कल्पना गुरुभूतं खलु। अतः रूपस्य कारणत्वे लाघवम्। अतः रूपमेव कारणम् इति वदामः इति चेत् न तथा न स्वीकर्तुं शक्यते। यतः रूपस्यैव कारणत्वं वदामः। वायोः त्वगिन्द्रियेण अग्रहणप्रसङ्गात्, तदा वायोः रूपं नास्ति खलु। तदा त्वगिन्द्रियेण वायोः प्रत्यक्षं कथं भवति, ग्रहीतुं कथं शक्यते इत्युक्ते इष्टापत्तिः। अस्माकम् इष्टापत्तिः वयं वदामः खलु, यत्र रूपं नास्ति तत्र न गृह्यते इति। अत्र रूपं नास्ति न गृह्यते, अस्माकम् इष्टापत्तिः इति। तदावत् उद्भूतस्पर्शः एव लाघवात् कारणम् अस्ति। भवतु उद्भूतरूपं लाघवात् कारणं न मा स्वीकरोतु, किन्तु उद्भूतस्पर्शः एव लाघवात् कारणं भवतु इति तेषां वादः। तदा प्रभायाः अप्रत्यक्षत्वे तु इष्टापत्तिरेव किं नेष्यते। यदा भवान् वदति तदा प्रभा इत्युक्ते तत्र मन्दप्रकाशः इति स्वीकर्तुं शक्यते। यत्र उष्णः न प्रतीयते तादृशः प्रभायाः अप्रत्यक्षत्वे तु इष्टापत्तिरेव। यदि स्पर्शवत्वमेव कारणमिति वदामः, तत्र स्पर्शत्वं स्वीकुर्मः, प्रभां स्प्रष्टुं शक्यते वा? प्रभां न शक्यते खलु। चक्षुषा रूपम् अस्ति चेदेव ग्रहीतुं शक्यते खलु। तत्र रूपं नास्ति चेत् स्पर्शनेन तस्य प्रत्यक्षं भवति वा इत्युक्ते न भवति। तत्र इष्टापत्तिः इति तु न इष्यते। यतः तस्मात् प्रभां पश्यामि इति व्यवहारः वर्तते, वायुं स्पृशामि इति व्यवहारः वर्तते। तद्व्यवहारम् अपलपितुं न शक्यते, नास्ति इति वक्तुं न शक्यते। अतः प्राचीनमते वा भवतु न नवीनमते वा भवतु, द्वयोरपि अङ्गीकार्यमेव प्रभां पश्यामि वायुं स्पृशामि। तत्र इष्टापत्तिः इति न केनापि अङ्गीक्रियते, तत्र नेष्यते। अतः प्रत्ययस्य सम्भवात् वायोरपि प्रत्यक्षं सम्भवत्येव। वायुं स्पृशामि इति कथं वदामः? वायोः प्रत्यक्षम् अस्माकं भवति खलु। अत एव खलु तत्र वायुं स्पृशामि इति वदामः। प्रत्यक्षं विना वक्तुं शक्यते वा इत्युक्ते बहिरिन्द्रियजन्यद्रव्यप्रत्यक्षमात्रे न रूपस्य न वा स्पर्शस्य हेतुत्वं। बहिरिन्द्रियजन्यद्रव्यप्रत्यक्षमात्रे तु रूपस्य वा न कारणं, स्पर्शस्य वा न हेतुत्वं। यतः वायुप्रभयोः एकत्वं गृह्यते एव, क्वचित् द्वित्वादिकमपि, क्वचित् संख्यापरिमाणादि अग्रहः दोषात् इत्याहुः। वायुप्रभयोः एकत्वं गृह्यते, तदा अनुगतः धर्मः नास्ति खलु। तत्र रूपमिति एकत्र, अन्यत् स्पर्शः इति एकत्र, द्वयोः तत्र सूत्रत्र द्वयं वर्तते खलु, तदपि गौरवमेव खलु। अतः अनुगतः धर्मः नास्ति खलु इत्युक्ते तदा किं वदन्ति, वायुप्रभयोरेकत्वं गृह्यते एव, कचित् वायुप्रभयोः एकत्वं गृह्यते एव। यदि वायुप्रभयोः एकत्वं तत्र गृह्यते, किन्तु वायोः एकत्वम् इत्युक्ते एकत्वसंख्या गृह्यते वा? न गृह्यते खलु।
चक्षुषा एकत्वसंख्या गृह्यते इति चेत् वायुप्रभयोः एकत्वं गृह्यते चेत् यदि द्वित्वादिकं वर्तते द्वितीयः वायुः अनुमीयते वायुः अनुमीयमानः खलु वायुः स्पर्शप्रत्यक्षम् वायुः अनुमीयते इति खलु तत्र तेषाम् अतः वायुप्रभयोः एकत्वं गृह्यते चेत् क्वचित् द्वित्वादिकमपि क्वचित् संख्यापरिमाणादि अग्रहः अपि एकत्वं कदा गृह्यते चेत् अपि यदि एकः वायुः एकत्वम् इति एकत्वं वदामः चेत् गृह्यते इति मन्यामहे वायुः एकः वायुः इति मन्यामहे प्रभा अपि एका अस्ति इति चक्षुषा मन्यामः एवं गृहीतं चेदपि द्वित्वादिकं वर्तते चेत् अपेक्षा बुद्ध्या द्वितीयः वायुः प्रसरति इत्यादिकम् उक्तं चेत् क्वचित् संख्या वा या तत् परिमाणादि वा अग्रहः एव भवति तत्र दोषः स्यात् दोषात् एतादीनां ग्रहणं न भवति तत्र वायुप्रभयोरेकत्वं गृह्यते एव क्वचित् द्वित्वादिकमपि क्वचित् संख्यापरिमाणादि अग्रहः अपि दोषात् इति आहुः इत्युक्ते धन्यवादाः नमस्कारः